परिवर्तनम्। कस्मिंश्चित् ग्रामे राजेशः रत्ना चेति दम्पती आस्ताम्। तौ लघुविषयम् अपि महान्तं कृत्वा भिन्नाभिप्रायकारणेन सदा कलहं कुरुतः स्म। तयोः कलहस्य कारणं श्रुत्वा प्रतिवेशिजनाः आश्चर्यचकिताः भूत्वा वदन्ति स्म, कृपया भवन्तौ लघुविषयस्य कारणेन कलहं न कुरुताम् इति। किन्तु तेन प्रयोजनं तु न भवति स्म। तयोः दम्पत्योः बहुकालतः अपत्यं न आसीत्। चिरकालानन्तरं तयोः रामः नाम पुत्रः जातः। तं पुत्रं प्राणवत् पालयतः स्म तौ दम्पती। तथापि तयोर्मध्ये कलहः तु न्यूनः न जातः एव। रामः यदा चिन्तनसमर्थः जातः तदा सः मातापित्रोः कलहस्वभावं सोढुं नाशक्तः। यदा ग्रामजनाः तयोः दम्पत्योः उपहासं कुर्वन्ति स्म तदा सः बहु खिन्नः भवति स्म। मातापितरौ कथं परिवर्तनीयौ इत्येव तस्य चिन्ता आसीत्। एवं 12 वर्षीयस्य एव तस्य मातापित्रोः कलहस्य विषयः शिरोवेदनाजनकः अभवत्। प्रतिदिनं सः धेनुः चारणार्थं नयति स्म। तत्रापि सः तम् एव विषयं चिन्तयन् उपविशति स्म। एवं यदा सः कदाचित् चिन्तयन् उपविष्टवान् आसीत् तदा तद्ग्रामीणः मन्त्रवादी तत्र आगतः। चिन्तामग्नं रामं दृष्ट्वा सः पृष्टवान्, रे बाल, कः क्लेशः भवतः? किमर्थम् एवं चिन्ताकुलः सन् भवान् उपविष्टवान् अस्ति इति। तदा रामः स्वस्य मातापित्रोः विषयं तस्मै निवेद्य, यावत् एतौ कलहं कुरुतः तावत् मम चिन्ता अपगता न भविष्यति इति उक्तवान्। तदा मन्त्रवादी उक्तवान्, भोः बाला, चिन्तां न करोतु। मातापित्रोः परिवर्तनम् आनेतुं भवता प्रथमम् आत्मनि परिवर्तनम् आनेतव्यम्। तदर्थं किं करणीयम् इति अहम् उपायं सूचयामि। अहं यथा वदामि तथा करोति चेत् भवतः समस्या परिहृता भविष्यति इति उक्त्वा किं करणीयम् इति तं सूचितवान्। सायङ्काले धेनूः गृहं प्रति नीत्वा रामः मातरम् उद्दिश्य, अम्ब, मम युतकं प्रक्षाल्य आतपे प्रसारयतु इति प्रातः एव भवतीम् उक्तवान् आसं खलु। भवती विस्मृतवती एव वा? एषः एकः पुत्रः अस्ति इत्यपि स्मरणं न भवति भवत्याः इति कोपेन उक्तवान्। पुत्रस्य वचनं श्रुत्वा रत्ना चकिता अभवत्। किमर्थं पुत्रः एवं वदति? कदापि सः पूर्वं मयि एवं कोपं न प्रदर्शितवान्। अपि च सः युतकं प्रक्षालयतु इति मां न उक्तवान् आसीदपि। किमर्थं सः वृथा कोपं कृतवान्? तस्मिन् दृश्यमानस्य एतादृशपरिवर्तनस्य कारणं किं स्यात् इति चिन्तयन्ती पुत्राय किमपि उत्तरम् अदत्त्वा तूष्णीं ततः वस्तूनि आनेतुम् आपणं प्रति गतवती। किञ्चित् समयानन्तरं राजेशः क्षेत्रतः प्रत्यागतवान्। गृहे उपविष्टं म्लानवदनं पुत्रं दृष्ट्वा सः पृष्टवान्, किं भोः, किमर्थम् एवम् उपविष्टः अस्ति भवान्? भवतः आरोग्यं सम्यक् नास्ति किम् इति। तदा रामः उक्तवान्, अस्मिन् गृहे मम विषये कः वा चिन्तयति? भवतोः तु परस्परं कलहार्थम् एव समयः पर्याप्तः न भवति इति। भवान् यद् वक्तुम् इच्छति तत् स्पष्टतया वदतु इति उक्तवान् रमेशः। तदा रामः उक्तवान्, धर्तुम् उत्तमानि वस्त्राणि एव न सन्ति मम। वर्षाकालः वा भवतु ग्रीष्मकालः वा भवतु मया तु रिक्तपादाभ्याम् एव अटनीयम्।
धर्तुं पादरक्षापि नास्ति। भवतोः एकमात्रा पुत्रस्य मम गतिः एतादृशी इति। पुत्रस्य वचनेन बहु खिन्नः राजेशः। अद्यपर्यन्तम् एषः स्वस्य विषये चिन्तनं न कृतवान्, स्वस्मै किमपि न याचितवान् अपि। तादृशः एव किमर्थम् अद्य एवं सञ्जातः इति चिन्तां कृतवान्। पितापुत्रयोः सम्भाषणसमये आपणात् प्रत्यागता रत्ना बहिः एव स्थित्वा तयोः सम्भाषणं श्रुतवती। पत्ये अपि पुत्रः रुष्टः अस्ति इति ज्ञातवती सा। रात्रौ भोजनसमये अपि विना कारणं मातापितृभ्यां कुपितवान् रामः। मन्त्रवादिनः सूचनानुसारं सप्ताहपर्यन्तम् अपि एवम् एव व्यवहृतवान् सः। पुत्रे जातम् एतादृशं परिवर्तनं सोढुम् अशक्ता रत्ना एकस्मिन् दिने पतिम् उक्तवती, भोः, पुत्रे किमपि परिवर्तनं भवता लक्षितमेव इति भावयामि। तस्य काचित् भूतचेष्टा एव कारणम् इति मम अभिप्रायः। अतः कस्यचित् मन्त्रवादिनः समीपम् एतं नयाम इति। तदा राजेशः उक्तवान्, मन्त्रवादिनः समीपं गमनं मास्तु, एतं मानसिकवैद्यस्य समीपं नयाम इति। भूतचेष्टां वैद्यः कथं वा निवारयति? मन्त्रवादी चेत् मन्त्रपठनेन अनुक्षणम् एव भूतोच्चाटनं करिष्यति इति उक्तवती रत्ना। एषा भूतचेष्टा न, एषः कश्चन मानसिकरोगः, अतः वैद्यस्य समीपम् एव गच्छाम इति उक्तवान् राजेशः। एवं तयोः मध्ये कलहः आरब्धः एव। कलहं कुर्वन्तौ तौ दृष्ट्वा रामः तूष्णीम् उपविष्टवान्। किञ्चित् कालानन्तरं सः तौ उक्तवान्, कलहः मास्तु, अस्माकं ग्रामस्य मन्त्रवादिनः समीपं चेत् अहम् आगमिष्यामि इति। पुत्रः आगमनम् अङ्गीकृतवान् इति तुष्टौ तौ द्वौ अपि कलहं परित्यज्य तं ग्रामस्य मन्त्रवादिनः समीपे नीतवन्तौ। मन्त्रवादिने सर्वं निवेद्य कथमपि एतं भूतपीडतः मुक्तं करोतु इति प्रार्थितवन्तौ च। अहं भवन्तौ प्रत्येकम् आहूय प्रश्नं पृच्छामि। यदि भवन्तौ सम्यक् उत्तरं दास्यतः तर्हि तं भूतपीडातः मुक्तं करिष्यामि इति उक्तवान् मन्त्रवादी। अनन्तरं सः रत्नाम् आहूय, रामः भवत्याः एव पुत्रः खलु इति पृष्टवान्। आम् इति उक्तवती रत्ना। अनन्तरं सः रमेशम् आहूय तम् एव प्रश्नं पृष्टवान्। तदा रमेशः अपि आम् इति उत्तरं दत्तवान्। अनन्तरं मन्त्रवादी तौ द्वौ अपि आहूय, भवतोः उत्तरं सम्यक् नास्ति, अतः सम्यक् चिन्तयित्वा आगामिसप्ताहे आगच्छताम् इति उक्तवान्। अनन्तरसप्ताहे यदा तौ गतवन्तौ तदा यथापूर्वं तौ पृथक् आहूय पृष्टवान् मन्त्रवादी। तदा राजेशः स्वबुद्धिमत्तां प्रदर्शयन् उक्तवान्, रामः मम पत्न्याः पुत्रः इति। रत्ना तु रामः मम एव पुत्रः इति उक्तवती। उभयोः अपि उत्तरं श्रुत्वा मन्त्रवादी हसन्, अधुना अपि भवन्तौ सम्यक् उत्तरं न दत्तवन्तौ, अतः इतोपि सम्यक् चिन्तनं कृत्वा आगामिसप्ताहे सम्यक् उत्तरं वदताम् इति उक्त्वा तौ प्रेषितवान्। रामस्य कोपशीलता तु दिने दिने वर्धते स्म। अतः चिन्ताक्रान्तौ रत्नाराजेशौ परस्परं समालोचनं कृत्वा किम् उत्तरं दातव्यम् इति उभौ अपि ऐकमत्येन निश्चित्य अनन्तरसप्ताहे मन्त्रवादिनः समीपं गतवन्तौ। यदा सः तौ प्रत्येकम् आहूय पृष्टवान्, तदा उभौ अपि रामः आवयोः पुत्रः इति उत्तरं दत्तवन्तौ।
तयोः उत्तरस्य श्रवणानन्तरं मन्त्रवादी तौ उक्तवान्, अद्य भवन्तौ सम्यक् उत्तरं दत्तवन्तौ। न केवलं तावत्, अद्य भवन्तौ स्वस्य स्वभावे अपि परिवर्तनम् आनीतवन्तौ स्तः। परस्परम् अवगत्य समञ्जनं कृत्वा जीवन्ति चेत् जीवनं सुखमयं भवति। मम अभिप्रायः एव समीचीनः इति विचिन्त्य यदि व्यवह्रियते तर्हि आजीवनम् अशान्तिः एव भवति। भवतोः कलहकारणतः एव रामः तथा जातः अस्ति। मम वचनानुसारम् एव सः तथा व्यवहृतवान् अस्ति, न तु पिशाचपीडितः। इतः परम् अपि एवम् एव सौहार्दतया जीवनं कुरुताम् इति। एवं रत्नाराजेशौ स्वदोषान् अवगत्य आत्मनि परिष्कारम् आनीय सुखेन जीवनं कृतवन्तौ। कथा समाप्ता।